अमृतं ब्रह्मणि ईशानमे मन्युसतः मन्युसति तदयं मयि अमृते अमृतं ब्रह्मणि आत्मा आत्मानि सतः आत्मा सति तदयं मयि अमृते अमृतं ब्रह्मणि पुनर्मा आत्मा पुनरायुरागात् पुनः प्राणा पुनराकूरमागात् वैश्वानश्रीविर्वारुतानः अन्तस्य गोपा एवं यदा लिङ्गमङ्गानि सम्पृश्य देवम् आत्मानाञ्च प्रत्युत आराधयेत् आराधितो मनुष्येषु शुद्धैदेव आराधभिः आराधभक्त्यान्तं मां गृहमहेश्वरः आत्मा वहन्तु हरया सुचेत श्वेतश्रे सगेदमद्भिः वाता जिरारे बलवद्य मनोजवरायैः शीघ्रं मम आवयः सर्वो ओम तत्पुरुषात्महे महादेवाय तन्नो प्रचोदयात् सांघं सायुधं सावानं सशक्ति पत्नी पुत्रपराधमेतं श्री उमापार्थिव स्वामिने नमः आवाहयामि स्थापयामि पूजयामि स्थापितो भव सुस्थिरो भव वरदो भव।